अद्य गान्धीनगरे भारतीय रक्षा प्रदर्शिन्याः शुभारम्भं करिष्यति। प्रवर्तमानस्य संस्करणस्य विषयः अस्ति पाथ टू प्राइड इति। प्रधानमंत्री नरेंद्र मोदी अद्य गुजराते नैकासां विकासकार्याणां शुभारम्भं शिलान्यासं च करिष्यति। अडालजे मिशन स्कूल ऑफ एक्सीलेंस इत्यस्य शुभारम्भं करिष्यति। जूनागढ़ राजकोटाय च विकासोपहारं प्रदास्यति। ऐषमः इंडिया अर्बन हाउसिंग कॉन्क्लेव इति सम्मेलनमपि उद्घाटयिष्यति। केंद्रीय शिक्षा कौशल विकास मंत्री धर्मेन्द्र प्रधानः नेशनल क्रेडिट फ्रेमवर्क इत्यत्र सार्वजनिक परामर्शस्य समारम्भं करिष्यति। परामर्शः एषः विद्यालयीय शिक्षायै उच्चशिक्षायै अथ कौशलवर्धापनाय आरप्स्यते। एषः क्रेडिट फ्रेमवर्क अर्थात् प्रारूपः अकादमिक व्यावसायिक शिक्षण घटकपरम् एकीकरणं सक्षमं करिष्यति। संयुक्त राष्ट्र महासचिवः एंटोनियो गुटेरस इत्येषः भारतस्य आधिकारिक यात्रायाः प्रथमे दिने एंटोनियो गुटेरस मुम्बईस्थे आतंकी आक्रमणे पीडितेभ्यः श्रद्धाञ्जलिम् अर्पयिष्यति। IIT मुम्बई महानगरे भारतस्य 75 वर्षपूर्तिः संयुक्त राष्ट्र भारतयोः सहभागिता दक्षिण सहयोग सुदृढीकरण विषयेषु स्वीयं सम्बोधनं प्रकाशयिष्यति। यूक्रेनस्य विदेशमन्त्री दिमित्रो कुलेबा प्रोक्तवान् यत् यूक्रेनः कमिकेज ड्रोन आक्रमणानन्तरम् ईरान देशेन साकं राजनयिक सम्बन्ध विच्छेदं करिष्यति। अपरतः ईरानेन कथितः यत् सः रूस देशाय अधिकाधिकानि मारणास्त्राणि प्रदास्यति। ICC 20x20 विश्व चषक वार्मअप स्पर्धा अद्य भारतं न्यूजीलैंड दलं सम्मुखीकरिष्यति। तत्रैव चयन श्रृंखला परा स्पर्धा प्रथमा क्रीडा अद्य आयरलैंड दलं स्कॉटलैंड दलं चान्तरा भविष्यति। द्वितीये चयन श्रृंखला परे द्वन्द्वे वेस्ट इंडीज जिम्बाब्वे दलयोः मध्ये स्पर्धा। अभिवादये अहमस्मि ऋचा। अत्र भवतां भवतीनां च स्वागतं DD न्यूज़ प्रसारणेऽस्मिन्। अथ वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्यतः गुजरातस्य द्विदिवसीय यात्रायां वर्तते। श्रीमोदी गुजरातस्य विकासाय 77,615 कोटि रूप्यकाणां परियोजनानां लोकार्पणं शिलान्यासश्च करिष्यति। अपि च प्रधानमन्त्री गान्धीनगरे भारतीय रक्षा प्रदर्शिन्याः शुभारम्भं करिष्यति। अनेन सहैव अडालज स्थले मिशन स्कूल ऑफ एक्सीलेंस इत्यस्य शुभारम्भं करिष्यति। अभियानमिदं राज्ये विद्यालयीय शिक्षा समुन्नयनाय साहाय्यं भविष्यति। प्रधानमन्त्री जूनागढ़े जलापूर्ति परियोजनायाः निर्माणस्य आधारशिलाम् अपि संस्थापयिष्यति। प्रधानमन्त्री नरेंद्र मोदी दृश्य श्रव्य तंत्र माध्यमेन गुजरातस्य लोथल स्थले राष्ट्रिय सामुद्रिक रिक्त परिसर स्थलीयं निर्माण कार्यं समीक्षितवान्। ध्येयं यत् लोथल स्थलं हड़प्पा सभ्यतायाः प्रमुखेषु नगरेषु एकतमम् आसीत्। अथ स्थलमिदं सर्वाधिक पुरातन मानव निर्मिताय क्रोडान्वेषणाय प्रसिद्धम् अस्ति। क्षेत्रमिदं प्रायः 3,000 कोटि रूप्यकाणां व्ययेन भवति। एतस्य निर्माणकार्यम् ऐषमः मार्च मासे समारब्धम् आसीत्। प्रधानमन्त्री उक्तवान् यत् सामुद्रिक रिक्त परिसरस्य निर्माणे आधुनिक प्रविधेः प्रयोगः भवति, येन सामान्य जनाः अपि सारल्येन इतिहासम् अवगच्छन्तु। लोथल में ये जो हेरिटेज कॉम्प्लेक्स बन रहा है, उसको ऐसे बनाया जा रहा है कि भारत का सामान्य से सामान्य व्यक्ति भी इस इतिहास को आसानी से जान सके, समझ सके। इसमें अति आधुनिक तकनीक का प्रयोग करके बिल्कुल उसी युग को फिर से सजीव करने का प्रयास किया जा रहा है। हजारों वर्ष पहले का वही वैभव, वही सामर्थ्य इस धरती पर फिर जागृत किया जा रहा है।
प्रधानमन्त्री उक्तवान् यत् लोथल स्थलस्य उत्खनने प्राप्तानि नगराणि तत्कालीनाम् अर्बन् प्लानिंग इति नगरनिर्माणप्रक्रियां द्योतयन्ति। एताः प्रक्रियाः आधुनिके काले अपि अतोधिकं शिक्षयन्ति। लोथल की खुदाई में मिले शहर, बाजार और बंदरगाह के अवशेष उस दौर में हुई अर्बन प्लानिंग और आर्किटेक्चर के अद्भुत दर्शन कराते हैं। प्राकृतिक चुनौतियों से निपटने के लिए जिस प्रकार की व्यवस्था यहां थी, उसमें आज की प्लानिंग के लिए भी बहुत कुछ सीखने को है। सम्प्रति अल्पविरामः। हमारा डेजर्ट आ गया पर हमारी चैंपियन नहीं आई अब तक। बिल भरने के पहले तो आएगी ना। सो गर्ल्स, क्या हो रहा है? बिल हो रहा है। चल अपना कार्ड दे। पिन दे। RBI कहता है अपना पिन, OTP, CVV या इंटरनेट बैंकिंग पासवर्ड किसी को ना दे। ऑनलाइन बैंकिंग सिर्फ अपने ही कंप्यूटर, मोबाइल और सिक्योर नेटवर्क से करें। हाँ, ये खाने की चैंपियनशिप थी क्या? RBI कहता है जानकार बनिए, सतर्क रहिए। अलग हैं हम, ये रफ्तार नई है, ये रफ्तार सही है, ये जज्बा नया है, खुद ब खुद बयां है। आयशर प्राइमर G3, जज्बा नया, जीत नई। प्रधानमन्त्री नरेन्द्र मोदी इंटरपोल इत्यस्य 90तमायाः महासभायाः उद्घाटनसत्रे सम्मिलितः अभूत्। इंटरपोल इत्यस्य महासभा अद्यतः आरभ्य अक्टोबर मासस्य 21 दिनाङ्कपर्यन्तं प्रचलिष्यति। अस्मिन् उपवेशने इंटरपोल इत्यस्य 95,100 सदस्यदेशानां प्रतिनिधयः सहभागं भजिष्यन्ति। महासभेयं इंटरपोल इत्यस्य सर्वोच्च शासी निकायत्वेन वर्तते। इंटरपोल इत्यस्य 90तमायाः महासभायाः उद्घाटनसत्रं सम्बोधयन् प्रधानमन्त्री मोदी प्रोक्तवान् यत् आतङ्कवाद, भ्रष्टाचार समानाः वैश्विकसमस्याः सम्मुखीकर्तुं जगत् एकत्वभावं पालयेत्। There are many harmful globalized threats that the world faces. Terrorism, corruption, drug trafficking, poaching and organized crime. The pace of change of these dangers is faster than earlier. When threats are global, the response cannot be just local. It is time, and it is high time, that the world comes together to defeat these threats. प्रधानमन्त्री श्रीमोदी भारतीयारक्षिबलस्य प्रशंसां कृतवान्। उक्तवान् यत् विविधतायाः लोकतन्त्रस्य च उपस्थापनाय भारतं विश्वाय आदर्शभूतत्वेन अस्ति। Our police forces work with respecting the diversity and rights of the people promised by the Constitution. They not only protect the people, but also serve our democracy. Take the scale of India's free, fair and massive elections. Election involve arrangements for around 900 million electorals. This is close to the population of North and South American continents taken together. About 2.3 million police personnel are deployed to help with these elections. In upholding diversity and democracy, India is a case study for the world. केन्द्रीय शिक्षा कौशल विकास मंत्री धर्मेन्द्र प्रधानः अद्य नेशनल क्रेडिट फ्रेमवर्क इत्यत्र सार्वजनिक परामर्शस्य समारम्भं करिष्यति। एषः परामर्शः विद्यालयीय शिक्षायै, उच्च शिक्षायै अथ कौशलाय आरप्स्यते।
अवधेयं यत् धर्मेन्द्र प्रधानः गतदिने विद्यालयीय शिक्षायै उच्चशिक्षायै अथ कौशलाय नेशनल क्रेडिट फ्रेमवर्क अर्थात् प्रारूप निर्माण समित्या समम् एकम् उच्चस्तरीयम् उपवेशनं कृतवान् आसीत्, यत्र नेशनल क्रेडिट फ्रेमवर्क इत्यत्र सार्वजनिक परामर्शस्य प्रक्रियायाः समारम्भाय तेन स्वीया सहमतिः प्रकटिता। एषः क्रेडिट फ्रेमवर्क अर्थात् प्रारूपः अकादमिक व्यावसायिक शिक्षण घटकपरम् एकीकरणं सक्षमं करिष्यति अथ द्वयोः मध्ये गतिशीलतां सुनिश्चितं करिष्यति। संयुक्त राष्ट्र महासचिवः एंटोनियो गुटेरस इत्येषः त्रिदिनात्मिकीम् आधिकारिकयात्राम् उद्दिश्य भारतम् आयाति। यात्रायाः प्रथमे दिने एंटोनियो गुटेरस मुम्बईस्थे आतंकी आक्रमणे पीडितेभ्यः श्रद्धाञ्जलिम् अर्पयिष्यति। सममेव सः IIT मुम्बई महानगरे भारतस्य 75 वर्षपूर्ति संयुक्त राष्ट्र भारतयोः सहभागिता दक्षिण सहयोग सुदृढीकरण विषयेषु स्वीयं सम्बोधनं प्रकाशयिष्यति। यात्रायाः अन्तिमे चरणे एंटोनियो गुटेरस गुजराते आयोज्यमानेषु कार्यक्रमेषु सम्मिलितः भविष्यति। यूक्रेनस्य विदेशमन्त्री दिमित्रो कुलेबा प्रोक्तवान् यत् यूक्रेनः कामिकेज़ ड्रोन आक्रमणानन्तरम् ईरान देशेन साकं राजनयिकसम्बन्धविच्छेदपरं प्रस्तावम् उपस्थापितवान् अस्ति, यतोहि ड्रोन आक्रमणयन्त्राणि रूसदेशाय ईरान देशः एव उपलम्भयिष्यति। अपरतः ईरानेन कथितं यत् सः रूसदेशाय अधिकाधिकानि मारणअस्त्राणि प्रदास्यति। यूनिसेफ इत्यस्य प्रवक्ता कथितवान् यत् सोमालियायां भीषण शुष्कता कारणेन लक्षाधिकजनाः सङ्कटापन्नां स्थितिं सम्मुखीकुर्वन्तः सन्ति। राजधानी स्थिते बनादिर चिकित्सालये कुपोषणग्रस्तानां बालानां संख्या अनुदिनं वर्धमाना दृश्यते। चिकित्सकानाम् अनुसारं देशे पूर्वापेक्षया सर्वाधिका चिन्तावहा स्थितिः अस्ति। संयुक्त राष्ट्रेण सितंबर मासस्य आरम्भे एव शुष्कता परिकीया सञ्चेतना प्रसारिता आसीत्। अवधेयं यत् सोमालियायां प्रायः 5 लक्षतः अपि अधिकबालानां कुपोषणेन मृत्योः सम्भावना अस्ति। भारतीय जनता पार्टीति दलस्य नवदिल्लीस्थे मुख्यालये आगामी हिमाचल प्रदेशस्य निर्वाचनम् अवलम्ब्य उपवेशनम् अभूत्, यत्र प्रधानमन्त्री नरेन्द्र मोदी, दलाध्यक्षः JP नड्डा, दलस्य वरिष्ठनेता केन्द्रीय गृहमन्त्री अमित शाह, केन्द्रीय मन्त्री अनुराग ठाकुरः अपि च हिमाचल भाजपा दलस्य नैके प्रमुखनेतारः सम्मिलिताः अभूवन्। उपवेशने हिमाचले निर्वाचनम् उद्दिश्य प्रत्याशिनां चयनविषये गहनविचारविमर्शः सञ्जातः। भारतीय क्रिकेट दलस्य पूर्वः क्रीडाकुशलः रोजर बिन्नी इत्येषः BCCI इति क्रिकेट मण्डलस्य नवः अध्यक्षः चितो जातः। तत्रैव राजीवः शुक्ला उपाध्यक्षपदं, जयशाह सचिवपदं, आशीष शेलारः कोषाध्यक्षपदं अथ देवाजीतः सैकय्या संयुक्त सचिवपदं सम्भालयिष्यन्ति। अवधेयं यत् गत शताब्दस्य 83तमे वर्षे विश्व क्रिकेट स्पर्धायां येन भारतीय दलेन विजयः अधिगतः आसीत्, तस्मिन् दले रोजर बिन्नी अपि क्रीडति स्म। भारताय अमुना 27 निकषस्पर्धाः अथ 72 एकदिवसीयाः क्रीडाः क्रीडिताः सन्ति। ऑस्ट्रेलिया देशे ICC 20x20 विश्वचषक स्पर्धा अनुवर्तमाना अस्ति, यत्र वार्मअप स्पर्धायाम् अद्य भारतस्य द्वन्द्वः न्यूजीलैंड दलेन समं भविष्यति। स्पर्धा ब्रिस्बेन क्रीडाङ्गणे 1:30 आरप्स्यते। तत्रैव चयन श्रृंखला परायाः स्पर्धायाः प्रथमा क्रीडा अद्य आयरलैंड दलं स्कॉटलैंड दलं चान्तरा भविष्यति। अपरत्र द्वितीये चयन श्रृंखला परे द्वन्द्वे वेस्ट इण्डीज जिम्बाब्वे दलयोः मध्ये स्पर्धा भविष्यति। ICC 20x20 विश्वचषक स्पर्धायाः अन्तर्गतं क्वालिफायर प्रतियोगिता आयोज्यमानाः सन्ति।
बीत्याख्ये समूहे अद्य आयर्लैंड दलं स्कॉटलैंडेन समं स्पर्धिष्यति। स्वीये प्रथमे द्वन्द्वे स्कॉटलैंड दलेन वेस्टइंडीज दलं पराजितम् आसीत्। अतः आत्मविश्वासेन भरितम् एतत् दलं सुपर 12 इति समूहे निजस्थानं सुनिश्चेतुं प्रयत्नं करिष्यति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।